ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। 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 ज्ञानानन्दमयं
देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे ज्ञानानन्दमयं
ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। हयग्रीव हयग्रीव हयग्रीवेति वादिनं नरं मुञ्चन्ति पापानि दरिद्रमिव योषितः। हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जह्नुकन्याप्रवाहवत्। हयग्रीव हयग्रीव हयग्रीवेति यो ध्वनिः विशोभते च वैकुण्ठकवाटोद्घाटनक्षमः। श्लोकत्रयमिदं पुण्यं हयग्रीवपदाङ्कितं वादिराजयति प्रोक्तं पठतां सम्पदां पदम्। हयग्रीव हयग्रीव हयग्रीवेति वादिनं नरं मुञ्चन्ति पापानि दरिद्रमिव योषितः। हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जह्नुकन्याप्रवाहवत्। हयग्रीव हयग्रीव हयग्रीवेति यो ध्वनिः विशोभते च वैकुण्ठकवाटोद्घाटनक्षमः। श्लोकत्रयमिदं पुण्यं हयग्रीवपदाङ्कितं वादिराजयति प्रोक्तं पठतां सम्पदां पदम्। हयग्रीव हयग्रीव हयग्रीवेति वादिनं नरं मुञ्चन्ति पापानि दरिद्रमिव योषितः। हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जह्नुकन्याप्रवाहवत्। हयग्रीव हयग्रीव हयग्रीवेति यो ध्वनिः विशोभते च वैकुण्ठकवाटोद्घाटनक्षमः। श्लोकत्रयमिदं पुण्यं हयग्रीवपदाङ्कितं वादिराजयति प्रोक्तं पठतां सम्पदां पदम्। हयग्रीव हयग्रीव हयग्रीवेति वादिनं नरं मुञ्चन्ति पापानि दरिद्रमिव योषितः। हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जह्नुकन्याप्रवाहवत्। हयग्रीव हयग्रीव हयग्रीवेति यो ध्वनिः विशोभते च वैकुण्ठकवाटोद्घाटनक्षमः। श्लोकत्रयमिदं पुण्यं हयग्रीवपदाङ्कितं वादिराजयति प्रोक्तं पठतां सम्पदां पदम्। हयग्रीव हयग्रीव हयग्रीवेति वादिनं
नरं मुञ्चन्ति पापानि दरिद्रमिव योषितः हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जह्नुकन्याप्रवाहवत् हयग्रीव हयग्रीव हयग्रीवेति यो ध्वनिः विशोभते च वैकुण्ठकवाटोद्घाटनक्षमः श्लोकत्रयमिदं पुण्यं हयग्रीवपदाङ्कितं वादिराजयति प्रोक्तं पठतां सम्पदां पदम् हयग्रीव हयग्रीव हयग्रीवेति वादिनं नरं मुञ्चन्ति पापानि दरिद्रमिव योषितः हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जह्नुकन्याप्रवाहवत् हयग्रीव हयग्रीव हयग्रीवेति यो ध्वनिः विशोभते च वैकुण्ठकवाटोद्घाटनक्षमः श्लोकत्रयमिदं पुण्यं हयग्रीवपदाङ्कितं वादिराजयति प्रोक्तं पठतां सम्पदां पदम् हयग्रीव हयग्रीव हयग्रीवेति वादिनं नरं मुञ्चन्ति पापानि दरिद्रमिव योषितः हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जह्नुकन्याप्रवाहवत् हयग्रीव हयग्रीव हयग्रीवेति यो ध्वनिः विशोभते च वैकुण्ठकवाटोद्घाटनक्षमः श्लोकत्रयमिदं पुण्यं हयग्रीवपदाङ्कितं वादिराजयति प्रोक्तं पठतां सम्पदां पदम् हयग्रीव हयग्रीव हयग्रीवेति वादिनं नरं मुञ्चन्ति पापानि दरिद्रमिव योषितः हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जह्नुकन्याप्रवाहवत् हयग्रीव हयग्रीव हयग्रीवेति यो ध्वनिः विशोभते च वैकुण्ठकवाटोद्घाटनक्षमः श्लोकत्रयमिदं पुण्यं हयग्रीवपदाङ्कितं वादिराजयति प्रोक्तं पठतां सम्पदां पदम् हयग्रीव हयग्रीव हयग्रीवेति वादिनं नरं मुञ्चन्ति पापानि दरिद्रमिव योषितः हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जह्नुकन्याप्रवाहवत् हयग्रीव हयग्रीव हयग्रीवेति यो ध्वनिः विशोभते च वैकुण्ठकवाटोद्घाटनक्षमः
श्लोकत्रयमिदं पुण्यं हयग्रीवपदाङ्कितं वादिराजयति प्रोक्तं पठतां सम्पदां पदम् हयग्रीव हयग्रीव हयग्रीवेति वादिनं नरं मुञ्चन्ति पापानि दरिद्रमिव योषितः हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जह्नुकन्या प्रवाहवत् हयग्रीव हयग्रीव हयग्रीवेति यो ध्वनिः विशोभते च वैकुण्ठ कवाटोद्घाटनक्षमः श्लोकत्रयमिदं पुण्यं हयग्रीवपदाङ्कितं वादिराजयति प्रोक्तं पठतां सम्पदां पदम् हयग्रीव हयग्रीव हयग्रीवेति वादिनं नरं मुञ्चन्ति पापानि दरिद्रमिव योषितः हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जह्नुकन्या प्रवाहवत् हयग्रीव हयग्रीव हयग्रीवेति यो ध्वनिः विशोभते च वैकुण्ठ कवाटोद्घाटनक्षमः श्लोकत्रयमिदं पुण्यं हयग्रीवपदाङ्कितं वादिराजयति प्रोक्तं पठतां सम्पदां पदम् श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे स्वतःसिद्धं शुद्धस्फटिकमणिभूभृत्प्रतिभटम् सुधासद्रीचीविद्युतिभिरवदातत्रिभुवनम् अनन्तैस्त्रय्यन्तैरनुविहितहेषाहलहलम् हताशेषावद्यं हयवदनमीडीमहिमहः समाहारः साम्नां प्रतिपदमृचां धाम यजुषा लयः प्रत्यूहानां लहरिविततिर्बोधजलधेः कथादत्पक्षुभ्यत्कथककुलकोलाहलभवम् हरद्वन्तर्ध्वान्तं हयवदनहेषाहलहलः प्राची सन्ध्या काचिदन्तर्निशायाः प्रज्ञादृष्टेरञ्जनश्रीरपूर्वा वक्त्री वेदान् भातु मे वाजिवक्त्रा वागीशाख्या वासुदेवस्य मूर्तिः विशुद्धविज्ञानघनस्वरूपं विज्ञानविश्राणनबद्धदीक्षं दयानिधिं देहभृतां शरण्यं देवं हयग्रीवमहं प्रपद्ये अपौरुषेयैरपि वाक्प्रपञ्चैः अद्यापि ते भूतिमदृष्टपारां स्तुवन्नहं मुग्ध इति त्वयैव कारुण्यतो नाथ कटाक्षणीयः दाक्षिण्यरम्या गिरिशस्य मूर्तिः देवी सरोजासनधर्मपत्नी व्यासादयोऽपि व्यपदेश्य वाचः स्फुरन्ति सर्वे तव शक्तिलेशैः मन्दो भविष्यन्नियतं विरिञ्चः वाचान्निधे वञ्चितभागधेयः दैत्यापनीतान् दययैव भूयोऽपि अध्यापयिष्यो निगमान्न चेत्त्वम् वितर्कडोलां व्यवधूय सत्त्वे बृहस्पतिं वर्तयसे यतस्त्वम् तेनैव देवत्रिदशेश्वराणाम् अस्पृष्टडोलायितमाधिराज्यम् अग्नौ समिद्धार्चिषि सप्ततन्तोः आतस्थिवान् मन्त्रमयं शरीरम्
अखण्डसारैर्हविषां प्रदानैः आप्यायनं व्योम सदां विधत्से यन्मूलमीदृक्प्रतिभाति तत्त्वं या मूलमाम्नाय महाद्रुमाणां तत्त्वेन जानन्ति विशुद्धसत्त्वाः तामक्षरामक्षरमातृकां त्वाम् अव्याकृताद्याकृतवानसि त्वं नामानि रूपाणि च यानि पूर्वं शंसन्ति तेषां चरमां प्रतिष्ठां वागीश्वर त्वां त्वदुपज्ञवाचः मुग्धेन्दुनिष्यन्दविलोभनीयां मूर्तिं तवानन्दसुधाप्रसूतिं विपश्चितश्चेतसि भावयन्ते वेलामुदारामिव दुग्धसिन्धोः मनोगतं पश्यति यः सदा त्वां मनीषिणां मानसराजहंसं स्वयं पुरो भावविवादभाजः किं कुर्वते तस्य गिरो यथार्हम् अपि क्षणार्धं कलयन्ति ये त्वाम् आप्लावयन्तं विशदैर्मयूखैः वाचां प्रवाहैरनिवारितैस्ते मन्दाकिनीं मन्दयितुं क्षमन्ते स्वामिन् भवध्यानसुधाभिषेकात् वहन्ति धन्याः पुलकानुबन्धम् अलक्षिते क्वापि निरूढमूलम् अङ्गेष्विवानन्दधुमङ्कुरन्तम् स्वामिन् प्रतीचा हृदयेन धन्याः त्वध्यानचन्द्रोदयवर्धमानम् अमान्तमानन्दपयोधिमन्तः पयोभिरक्ष्णां परिवाहयन्ति स्वैरानुभावास्त्वदधीनभावाः समृद्धवीर्यास्त्वदनुग्रहेण विपश्चितो नाथ तरन्ति मायां वैहारिकीं मोहनपिञ्चिकान्ते प्राङ्निर्मितानां तपसां विपाकाः प्रत्यग्रनिःश्रेयससम्पदो मे समेधिरीशं तव पादपद्मे सङ्कल्पचिन्तामणयः प्रणामाः विलुप्तमूर्धन्यलिपिक्रमाणां सुरेन्द्रचूडापदलालितानां त्वदङ्घ्रिराजीवरजः कणानां भूयात् प्रसादो मयि नाथ भूयात् परिस्फुरन्नूपुरचित्रभानुं प्रकाशनिर्धूततमोऽनुषङ्गां पदद्वयीं ते परिचिन्महेन्तः प्रबोधराजीव विभातसन्ध्यां त्वत्किङ्करालङ्करणोचितानां त्वयैव कल्पान्तरपालितानां मञ्जुप्रणादं मणिनूपुरं ते मञ्जूषिकां वेदगिरां प्रतीमः सञ्चिन्तयामि प्रतिभादशास्तान् सन्धुक्षयन्तं समयप्रदीपान् विज्ञानकल्पद्रुमपल्लवाभं व्याख्यानमुद्रामधुरं करं ते चित्ते करोमि स्फुरिताक्षमालं सव्येतरं नाथकरं त्वदीयं ज्ञानामृतोदञ्जनलं पटानां लीलाघटीयन्त्रमिवाश्रितानां प्रबोधसिन्धोररुणैः प्रकाशैः प्रवालसङ्घातमिवोद्वहन्तम् विभावये देव सपुस्तकं ते वामं करं दक्षिणमाश्रितानां तमांसि भित्त्वा विशदैर्मयूखैः सम्प्रीणयन्तं विदुषश्चकोरान् निशामये त्वां नवपुण्डरीके शरद्घने चन्द्रमिव स्फुरन्तम् दिशन्तु मे देव सदा त्वदीयाः दयातरङ्गानुचराः कटाक्षाः श्रोत्रेषु पुंसाममृतं क्षरन्तीं सरस्वतीं संश्रितकामधेनुम् विशेषवित्पारिषदेषु नाथ विदग्धगोष्ठी समराङ्गणेषु जिगीषतो मे कवितार्किकेन्द्रान् जिह्वाग्रसिंहासनमभ्युपेयाः त्वां चिन्तयन् त्वन्मयतां प्रपन्नः त्वामुद्गृणन् शब्दमयेन धाम्ना स्वामिन् समाजेषु समेधिषीय स्वच्छन्दवादाहवबद्धशूरः नानाविधानामगतिः कलानां न चापि तीर्थेषु कृतावतारः ध्रुवं तवानाथ परिग्रहायाः नवं नवं पात्रमहं दयायाः अकम्पनीयान्यपनीतिभेदैः अलङ्कृशीरन् हृदयं मदीयम् शङ्काकलङ्कापगमोज्ज्वलानि तत्त्वानि संयञ्चि तव प्रसादात् व्याख्यामुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषन्नः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन् माम्
आविर्भूयादनघमहिमा मानसे वागधीशः वागर्थसिद्धिहेतोः पठत हयग्रीवसंस्तुतिं भक्त्या कवितार्किककेसरिना वेङ्कटनाथेन विरचितामेताम् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात्। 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 वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो
हंसः प्रचोदयात् ॐ हयग्रीवाय नमः। ॐ महाविष्णवे नमः। ॐ केशवाय नमः। ॐ मधुसूदनाय नमः। ॐ गोविन्दाय नमः। ॐ पुण्डरीकाक्षाय नमः। ॐ विष्णवे नमः। ॐ विश्वम्भराय नमः। ॐ हरये नमः। ॐ आदित्याय नमः। ॐ सर्ववागीशाय नमः। ॐ सर्वधराय नमः। ॐ सनातनाय नमः। ॐ सारस्वतप्रदाय नमः। ॐ वेदोदत्रे नमः। ॐ वेदनिधये नमः। ॐ वेदवेद्याय नमः। ॐ पुरन्धनाय नमः। ॐ पूर्णाय नमः। ॐ पूरयित्रे नमः। ॐ पुण्याय नमः। ॐ पुण्यकीर्तनाय नमः। ॐ परात्पराय नमः। ॐ परमात्मने नमः। ॐ परस्मै ज्योतिषे नमः। ॐ परेशाय नमः। ॐ परस्मै नमः। ॐ सकलोपनिषद्वेद्याय नमः। ॐ निष्कलाय नमः। ॐ सर्वशास्त्रकृते नमः। ॐ निराधराय नमः। ॐ निराकाराय नमः। ॐ निरीशाय नमः। ॐ निरुपद्रवाय नमः। ॐ निरञ्जनाय नमः। ॐ निष्कलाङ्गाय नमः। ॐ नित्यदृप्ताय नमः। ॐ निरामयाय नमः। ॐ चिदानन्दमयाय नमः। ॐ साक्षिणे नमः। ॐ शरण्याय नमः। ॐ सर्वदायकाय नमः। ॐ श्रीमते नमः। ॐ लोकत्रयाधीशाय नमः। ॐ शिवाय नमः। ॐ अक्षमालज्ञानमुद्राङ्कितहस्ताय नमः। ॐ वरप्रदाय नमः। ॐ पुराणपुरुषाय नमः। ॐ श्रेष्ठाय नमः। ॐ शरण्याय नमः। ॐ परमेश्वराय नमः। ॐ शान्ताय नमः। ॐ दान्ताय नमः। ॐ जितक्रोधाय नमः। ॐ जितमित्राय नमः। ॐ जगन्मयाय नमः। ॐ जरामृत्युहराय नमः। ॐ जीवाय नमः। ॐ जयताय नमः। ॐ जाड्यनाशाय नमः। ॐ जपप्रियाय नमः। ॐ जपस्तुत्याय नमः। ॐ जपकृते नमः। ॐ प्रियकृते नमः। ॐ प्रभवे नमः। ॐ विमलाय नमः। ॐ विश्वरूपाय नमः। ॐ विश्वगोप्त्रे नमः। ॐ विधिस्तुताय नमः। ॐ विधये नमः।
ॐ प्रणवोद्गीतवपुषे नमः। ॐ शिवस्तुताय नमः। ॐ शान्तिदाय नमः। ॐ शान्तिपारगाय नमः। ॐ श्रेयप्रदाय नमः। ॐ श्रुतिमयाय नमः। ॐ श्रेयसां पथये नमः। ॐ ऐश्वर्याय नमः। ॐ अच्युताय नमः। ॐ अनन्तरूपाय नमः। ॐ प्राणदाय नमः। ॐ पृथिवीपतये नमः। ॐ अव्यक्ताय नमः। ॐ सर्वसाक्षिणे नमः। ॐ तमोहराय नमः। ॐ अज्ञाननाशकाय नमः। ॐ ज्ञानिने नमः। ॐ पूर्णचन्द्रसमप्रभाय नमः। ॐ ज्ञानदाय नमः। ॐ वाक्पतये नमः। ॐ योगीशाय नमः। ॐ सर्वकामदाय नमः। ॐ महामौनिने नमः। ॐ मौनीशाय नमः। ॐ श्रेयसां निधये नमः। ॐ हंसाय नमः। ॐ परमहंसाय नमः। ॐ भयध्वंसिने नमः। ॐ विराजे नमः। ॐ स्वराजे नमः। ॐ शुद्धस्फटिकशङ्काशाय नमः। ॐ आदिमध्यन्तरहिताय नमः। ॐ सर्ववागीश्वराय नमः। ॐ विश्वसुन्दराय नमः। ॐ वाजीवक्त्रवासुदेवाय नमः। ॐ विशुद्धविज्ञानघनस्वरूपाय नमः। ॐ मन्त्रमयशरीराय नमः। ॐ मञ्जुप्रणादं वेदगिरं मञ्जुषिकाय नमः। ॐ श्रीलक्ष्मी हयग्रीवाय नमः। इति श्री हयग्रीवष्टोत्तरशतनामावळि सम्पूर्णम्।